मम प्रियाः देशवासिनः नमस्कारः। मन की बात कार्यक्रमे भवतां समेषां स्वागतम्। एतेषु दिनेषु चैम्पियन्स् ट्रॉफी इत्याख्या प्रतियोगिता प्रवर्तमाना अस्ति। सर्वत्र क्रिकेट् क्रीडायाः एव परिवेशः वर्तते। क्रिकेट् क्रीडायां शतकस्य कीदृशः रोमाञ्चः भवति इति तु वयं सम्यक्तया जानीमः। परम् अद्य अहं भवद्भिः सह क्रिकेट् विषये नैव अपि तु भारतेन अन्तरिक्षक्षेत्रे यत् शतकरूपं श्रेष्ठप्रदर्शनं कृतं तद्विषये संवादं कुर्याम्। विगते मासे देशः इस्रो संघटनेन यत् 100तमं प्रक्षेपणयन्त्रं सफलतया प्रक्षिप्तं तस्य साक्षिणः वयम् अभवाम। इदं केवलं संख्यामात्रं नास्ति, अपि तु एतेन अन्तरिक्षविज्ञानदिशि नूतनशिखराणां प्रापणपरः अस्माकं सङ्कल्पः अपि ज्ञातो भवति। अस्माकम् अन्तरिक्षयात्रायाः आरम्भः अत्यन्तं सामान्यरीत्या आरब्धः आसीत्। एतस्मिन् प्रतिपदम् अनेकानि समाह्वानानि आसन्, परम् अस्माकं वैज्ञानिकाः विजयं प्राप्तवन्तः, सर्वदैव च अग्रेसराः आसन्। यथा समयम् अन्तरिक्षक्षेत्रे अस्माकं सफलतानां सूचिः दीर्घा जाता। प्रक्षेपकस्य निर्माणं भवेत्, चन्द्रयानस्य सफलता वा, मङ्गलयानं भवतु, आदित्य L1 इत्येतत् उत एकेन एव प्रक्षेपकेन एकस्मिन् एव काले 4,100 उपग्रहाणाम् अन्तरिक्षप्रेषणपरम् अभूतपूर्वम् अभियानम् इस्रो इति सङ्घटनस्य सफलतायाः क्षेत्रम् अत्यन्तम् अभिवृद्धमस्ति। विगतेषु 10 वर्षेषु अपि प्रायः 6,400 संख्याकाः उपग्रहाः प्रक्षिप्ताः। एतेषु अन्यदेशानामपि बहवः उपग्रहाः सम्मिलिताः सन्ति। कतिपयेषु एव वर्षेषु एका विशेषवार्ता एषा अपि प्रवर्तमाना अस्ति यत् अन्तरिक्षवैज्ञानिकानाम् आस्माकीने दले नारीशक्तेः सहभागिता सततं वर्धमाना अस्ति। एतद्दृष्ट्वा अपि अहं प्रसीदामि यदद्यत्वे अन्तरिक्षक्षेत्रम् अस्माकं युवभ्यः अत्यन्तं रुचेः विषयः संवृत्तः। केभ्यश्चित् वर्षेभ्यः पूर्वमपि केनापि चिन्तितं स्यात् यत् एतस्मिन् क्षेत्रे नवोद्योगाः भविष्यन्ति, किं च अन्तरिक्षक्षेत्रीयाः सहस्राधिकाः नैजसमवायाः एतस्मिन् क्षेत्रे भविष्यन्ति। अस्माकं ये युवानः जीवने किञ्चित् रोमाञ्चकरम् उत्तेजकं वा कर्तुं वाञ्छन्ति, तेभ्यः अन्तरिक्षक्षेत्रम् उत्कृष्टः विकल्पः सञ्जायते। सखायः, आगामिषु कतिपयेषु एव दिनेषु वयं राष्ट्रियविज्ञानदिनम् आचरिष्यामः। विज्ञानक्षेत्रे अस्माकं बालानां यूनां वा रुचिः उत्साहः च महत्त्वम् आवहति। एतस्मिन् सन्दर्भे मम विचारः एकः अस्ति यं भवन्तः वन डे एज ए साइंटिस्ट अर्थात वैज्ञानिकत्वेन एकं दिनम् इत्येतत् वक्तुं शक्नुवन्ति। अर्थात भवन्तः स्वकीयम् एकं दिनं वैज्ञानिकरूपेण यापयन्तु। भवन्तः स्वीय सुविधायाः अनुसारं कमपि दिनं चिन्वन्तु। तद्दिने भवन्तः काञ्चन प्रयोगशालां, तारामण्डलम् उत अन्तरिक्षकेन्द्रसम्बद्धानि स्थलानि अवश्यं गच्छन्तु। अनेन विज्ञानविषयिणीं भवदीया जिज्ञासा अभिवृद्धा भवेत्। अन्तरिक्षम् अथ विज्ञानम् इत्येताभ्यां सदृशम् एकम् इतोपि क्षेत्रम् अस्ति यस्मिन् भारतं तीव्रगत्या स्वकीयम् अभिज्ञानं स्थापयदस्ति। एतत् क्षेत्रमस्ति AI अर्थात् कृत्रिमबुद्धिमत्ता इत्येतस्य। अनतिचिरम् एव अहं कृत्रिमबुद्धिमत्ता सम्बद्धे एकस्मिन् विशिष्टसम्मेलने सहभागं कर्तुं पेरिस् नगरं गतः आसम्। तत्र विश्वेन एतस्मिन् क्षेत्रे भारतस्य प्रगतेः मुक्तकण्ठेन प्रशंसा कृता। अस्माकं देशवासिनः अद्यत्वे AI इत्यस्य उपयोगं कथं कुर्वन्ति एतेषाम् उदाहरणानि अपि अस्मत्समक्षं सन्त्येव। नाम यथा तेलंगाना राज्यस्य आदिलाबाद इत्यत्र प्राशासनिकविद्यालयस्य एकः शिक्षकः अस्ति थोडासम कैलाश इति नामधेयः। डिजिटल अर्थात आंकिकरीत्या गीतसङ्गीते तदीया रुचिः अनेकासां जनजातीय भाषाणां संरक्षणार्थम् अति महत्त्वपूर्णं कार्यं विदधाति। सः कृत्रिमबुद्धिमत्ता प्रविधेः सहायतया कोलामी भाषायां गीतं विरच्य उत्कृष्टं कृतवान्। सः AI प्रविधेः उपयोगं कोलामी भाषामतिरिच्य अन्यासामपि भाषाणां गीतरचनार्थं कुर्वन् अस्ति। जनसञ्चारमाध्यमेषु तदीयानि गीतानि आदिवासी क्षेत्रस्य अस्माकं भगिनी भ्रातृभ्यः अत्यन्तं रोचन्ते।
अंतरिक्षक्षेत्रं भवतु किं च कृत्रिमबुद्धिमत्ताक्षेत्रम् अस्माकं यूनां वर्धमाना सहभागिता नूतन क्रांतिं जनयति। नूतन प्रविधीनां स्वीकारे अथ प्रयोगे भारतीयाः कथमपि पृष्ठता न सन्ति। मम प्रियाः देशवासिनः, अग्रिममासे अर्थात् मार्च मासे 8 दिनाङ्के अन्ताराष्ट्रिय महिला दिवसः अस्ति। एषः नारीशक्तिं प्रति कृतज्ञतां प्रकटीकर्तुं विशेषावसरः भवति। देवी माहात्म्ये लिखितमस्ति, विद्याः समस्ताः तव देवी भेदाः स्त्रियः समस्ताः सकला जगत्सु। अर्थात् सर्वाः विद्याः देव्याः विभिन्न स्वरूपाणाम् अभिव्यक्तयः वर्तन्ते। अथ जगतः सकलायां नारीशक्तौ अपि देव्याः एव प्रतिरूपम् अस्ति। अस्माकं संस्कृत्यां पुत्रीणां स्थानं सर्वोपरि भवति। देशस्य मातृशक्तेः अस्माकं स्वतन्त्रता संग्रामे संविधान निर्माणे च महत्वपूर्णा भूमिका वर्तते। संविधान सभायाम् अस्माकं राष्ट्रियध्वजं प्रस्तुतं कुर्वती हंसा मेहता इत्येषा यत् उक्तवती तस्याः एव स्वरम् अहं भवतां समक्षमत्र प्रकाशयामि। एतद् उचितम् एव यद् एषः प्रथमः ध्वजः यः अस्यां भव्यसभायाम् उत्तोलितः भवेत् सः भारतस्य महिलानां पक्षतः उपहारस्वरूपेण प्रदत्तः स्यात्। वयं भगवा अर्थात् नारङ्गवर्णं धृतवत्यः, वयं देशस्य स्वतन्त्रतायै सङ्घर्षं कृतवत्यः, कष्टानि अनुभूतवत्यः अथ बलिदानं कृतवत्यः। अधुना च वयं स्वीयलक्ष्यं प्राप्तवत्यः, स्वीयस्वतन्त्रतायाः प्रतीकरूपं प्रस्तुतवत्यः। परं वयं पुनरेकवारं राष्ट्राय स्वीयसेवाः समर्पयामः। वयं महते भारताय कार्यं कर्तुम् एतादृशस्य एकस्य राष्ट्रस्य निर्माणार्थं प्रतिज्ञां कुर्मः यद्धि राष्ट्रेषु अन्यतमं राष्ट्रं भविष्यति। वयं तादृशीं स्वतन्त्रताम् अक्षुण्णां स्थापयितुं महते उद्देश्याय च कार्यप्रतिज्ञां साधयामः, या हि अस्माभिः प्रयत्नपूर्वकम् अर्जितास्ति इति। सखायः हंसा मेहता इत्येषा राष्ट्रियध्वजस्य निर्माणात् आरभ्य तस्य कृते समग्र देशतः या महिलाः स्वीयप्राणाहुतिं समर्पितवत्याः तासां सर्वासां योगदानं सभायां प्रस्तुतवती आसीत्। तस्याः विचारः आसीत् यत् अस्माकं त्रिवार्णिकध्वजे नारङ्गवर्णात् अपि एषा एव भावना समुत्पन्ना भवति। तया विश्वासः प्रकटितः आसीत् यत् अस्माकं नारीशक्तिः भारतं सुदृढीकर्तुं समृद्धरूपं च निर्मातुं स्वीययोगदानं प्रदास्यति। अद्यत्वे तस्याः वक्तव्यं प्रामाणिकं जायते। भवन्तः किमपि क्षेत्रं पश्यन्तु, ज्ञातुं समर्थाः भवेयुः यत् सर्वत्र महिलानां योगदानं व्यापकं वर्तते। सखायः, अस्मिन् महिला दिवसे अहम् एकस्य नूतन प्रकल्पस्य आरम्भं कुर्वन् अस्मि यः अस्माकं नारीशक्तिं प्रति समर्पितः भवेत्। अस्मिन् विशिष्टावसरे अहम् एक्स, इंस्टाग्राम इत्येतेषु जनसञ्चारमाध्यमेषु मम स्वकीयानि लेखाविवरणानि देशस्य प्रेरणाप्रदातृभ्यः महिलाभ्यः एकदिवसार्थं समर्पयामि। याः महिलाः विभिन्नक्षेत्रेषु उपलब्धीः प्राप्तवत्यः, नवाचारं कृतवत्यः, मार्च मासे 8 दिनाङ्के ताः महिलाः स्वीय अनुभवान् देशवासिनां समक्षं प्रस्तुष्यन्ति। यद्यपि प्लेटफॉर्म अर्थात् पटलं मदीयं भविष्यति, परं तत्र तासाम् अनुभवाः समाह्वानानि उपलब्धयश्च चर्चिष्यन्ते। यदि भवत्यः इच्छन्ति यद् एषः अवसरः भवतीभ्यः अपि स्यात् तर्हि नमो ऐप् इत्यत्र निर्मितस्य फोरम् इत्यस्य माध्यमेन अस्मिन् प्रयोगे स्वीय सहभागं कुर्वन्तु। अथ एक्स, इंस्टाग्राम इत्यत्र मम लेखा माध्यमेन विश्वे स्वीयानुभवान् सन्देशान् च प्रसारयन्तु। तर्हि आगच्छन्तु, एतस्मिन् महिला दिवसे वयं मिलित्वा नारीशक्तिं परिकीर्तयामहे, सम्मानं नमनं च कुर्महे। मम प्रियाः देशवासिनः, भवत्सु बहवः जनाः तादृशाः भवेयुः ये उत्तराखण्डराज्ये राष्ट्रियक्रीडानाम् आनन्दम् अनुभूतवन्तः स्युः। देशस्य 11,000 क्रीडापटवः एतासु क्रीडासु भव्यं प्रदर्शनं कृतवन्तः। एतेन आयोजनेन देवभूमेः एकं नूतनं स्वरूपं प्रदर्शितं जातम्। साम्प्रतम् उत्तराखण्डराज्यं देशे स्ट्रांग स्पोर्टिंग फोर्स अर्थात् दृढक्रीडाबलत्वेन अग्रे सरति। उत्तराखण्डस्य क्रीडकाः अपि भव्यं प्रदर्शनं कृतवन्तः।
ऐषमः उत्तराखण्डराज्यं 7मं स्थानं प्राप्तवत्। एषा हि क्रीडाशक्तिः अस्ति या व्यक्तीन् समुदायान् च समेत्य सकलराज्ये परिवर्तनं कर्तुं शक्नोति। अनेन एकतः यत्र युवजनाः प्रेरिताः भवन्ति अथ परत्र कल्चर ऑफ एक्सेलेंस इति उत्कृष्टता भावपरा संस्कृतिः अपि अभिवृद्धा भवति। सखायः अधुना सकले देशे एतासां क्रीडानां कतिपय विशेष प्रदर्शनानाम् अतिमात्रं चर्चा अस्ति। एतासु क्रीडासु सर्विसेज इत्यस्य सर्वाधिक स्वर्णपदक विजेतृ दलाय मम वर्धापनानि। ये राष्ट्रीय क्रीडासु सहभागं कृतवन्तः ते सर्वे क्रीडकाः श्लाघनीयाः सन्ति। अस्माकं बहवः क्रीडकाः खेलो इंडिया इत्यनेन क्रीडाभियानेन समक्षम् आगताः। हिमाचल प्रदेशस्य सावन बरवालः, महाराष्ट्रस्य किरण मात्रे, तेजस शिरसे उत वा आंध्र प्रदेशस्य ज्योति याराजी एते सर्वे क्रीडकाः देशाय नूतनाम् आशां प्रदत्तवन्तः। उत्तर प्रदेशस्य कुन्तक क्षेपकः सचिन यादवः, हरियाणा राज्यस्य च उच्चकूर्दन क्रीडिका पूजा, कर्णाटकस्य तरणपटुः धीनिधि देसिन्धुः च देशवासिनां चेतांसि विजितवन्तः। एतैः त्रिभिः अपि नूतन राष्ट्रिय मानाङ्कनानि विरच्य सर्वे आश्चर्यान्विताः कृताः। एतासु राष्ट्रिय क्रीडासु किशोर विजेतॄणां संख्या तु आश्चर्यकरी अस्ति। 15 वर्षीयः लक्ष्यवेधकः गेविन एंटनी इत्येषः, उत्तर प्रदेशस्य 16 वर्षीया गोलकक्षेपिका अनुष्का यादवः, मध्य प्रदेशस्य 19 वर्षीयः पॉल वॉल्टर इति क्रीडापटुः देवकुमार मीणा च स्पष्टं कृतवन्तः यत् भारतस्य क्रीडा सम्बद्धं भविष्यम् अति प्रतिभासम्पन्नयूनां हस्तेषु अस्ति। उत्तराखण्डे आयोजिताभिः राष्ट्रिय क्रीडाभिः एतत् अपि स्पष्टीकृतं यत् ये कदापि पराजयं न स्वीकुर्वन्ति ते निश्चयेन सफलतां प्राप्नुवन्ति। सुस्थित्या कोऽपि विजेता भवितुं न शक्नोति। अहं प्रसन्नोऽस्मि यदस्माकं युवक्रीडकानां संकल्पेन अनुशासनेन चाद्य भारतं ग्लोबल स्पोर्टिंग पावर हाउस अर्थात् विश्व क्रीडा शक्ति केन्द्रं भवितुं तीव्रगत्या अग्रेसरति। मम प्रियाः देशवासिनः, देहरादून नगरे राष्ट्रिय क्रीडानां शुभारम्भावसरे मया एकः महत्वपूर्ण विषयः समानीतः, येन देशे नूतन चर्चा आरब्धा। एषः विषयोऽस्ति ओबेसिटी अर्थात् स्थूलता। एकं सुष्ठु स्वस्थ राष्ट्रं भवितुम् अस्माभिः स्थूलता सम्बद्धानां समस्यानां निराकरणं करणीयं भवेत्। एकस्य सर्वेक्षणस्य अनुसारेण प्रत्येकं 8 जनेषु एकः स्थूलता समस्याभिः ग्रस्तः अस्ति। विगत वर्षेषु स्थूलतायाः प्रकरणानि द्विगुणितानि जातानि। इतोपि अधिकचिन्तायाः विषयः अस्ति यतोहि बालेषु स्थूलतायाः समस्याः चतुर्गुणिताः जाताः। विश्व स्वास्थ्य संघटनस्य अनुसारं 22,200 वर्षे सकलेपि विश्वस्मिन् 250 कोटि संख्याकाः जनाः स्थूलाः आसन्, अर्थात् आवश्यकतायाः अधिकः भारः तेषाम् आसीत्। एतत् आङ्कीकीयं विवरणम् अति गभीरम् अस्ति। अथ अस्माभिः विमर्शः करणीयः यत् अस्य कारणं किम्। अतिभारः स्थूलता वा विभिन्न रोगाणां समस्यानां च कारणं भवति। वयं सर्वे मिलित्वा लघुप्रयासैः एतत् समाह्वानं सम्मुखीकर्तुं शक्नुमः। यथा एका प्रक्रिया मया पूर्वम् उक्ता, भोज्ये उपयुज्यमाने तैले प्रतिशतं दशमिता अपचितिः। भवन्तः संकल्पं कुर्वन्तु यत् प्रतिमासं प्रतिशतं दशमितस्य न्यूनतैलस्य उपयोगं करिष्यन्ति। यत् तैलं भोजनार्थं क्रीणन्ति तदा क्रयणसमये एव 10% न्यूनतैलं क्रेष्यन्ति। स्थूलतां सम्मुखीकर्तुम् एषः पदक्षेपः महत्वपूर्णः भविष्यति। अद्य अहं मन की बात कार्यक्रमे एतस्मिन् एव विषये विशेष सन्देशान् भवतां सर्वेषां कृते प्रसारयामि। येषाम् आरम्भः ओलम्पिक पदक विजेत्रा नीरज चोपड़ा वर्येण सह क्रियते, यः स्वयमेव स्थूलतां नियन्त्रयितुं सफलः जातः।
सभी को नमस्ते। मैं नीरज सर्वेभ्यः नमस्कारः। आज आप सभी को अहमस्मि नीरज चोपड़ा। अद्य भवद्भ्यः सूचयितुमिच्छामि यत् अस्माकं माननीयेन प्रधानमन्त्रिणा श्री नरेन्द्र मोदी वर्येण मन की बात संस्करणे ओबेसिटी इति विषये चर्चा कृतास्ति, यो हि अस्मद्देशाय अतीव महत्त्वपूर्णः विषयोऽस्ति। अपि च अहं कदाचित् विषयोऽयं मयापि सम्बद्धोऽस्ति इति अनुभवामि, यतो हि यदा अहं क्रीडाङ्गणं प्रति गमनारम्भम् अकरवं तस्मिन् कालेपि अहं भूरिशः स्थूलकायः आसम्। यदा चाहं प्रशिक्षणारम्भम् अकरवं, सम्यक् आहारस्य ग्रहणारम्भम् अकरवं, तदा पर्याप्ततया स्वास्थ्ये परिष्कारः समारब्धः। तदनन्तरं यदा अहम् एकः नियमितः क्रीडकः अभवं, तस्मिन् कालेपि प्रशिक्षणमिदं बहुपकारकम् अभवत्। सहैव हि अहम् एतदपि वक्तुमिच्छामि यत् ये अभिभावकाः सन्ति तेऽपि बहिरङ्गां कामपि एकां क्रीडां क्रीडन्तु, स्वकीयान् बालान् अपि नयन्तु, अपि च एकां स्वास्थ्यप्रदां जीवनचर्यां निर्मापयन्तु, उत्तमं खाद्यं खादन्तु, आत्मनः शरीराय होरेकाम् उतो वा यावदपि कालं भवन्तः दातुं प्रभवन्ति तावत् कालं व्यायामाय यच्छन्तु। अत्राहमपि चैकं तथ्यं योजयितुमिच्छामि यत् कश्चित् कालपूर्वमेव अस्माकं प्रधानमन्त्रिणा प्रोक्तमासीत् यत् तैलं भोजन निर्माणे प्रयोजनीयमस्ति तत् तैलं प्रतिशतं 10 यावत् न्यूनं कुर्वन्तु इति। यतो हि बहुधा वयं तादृशानि तैलसाधितानि वस्तूनि खादामः येन ओबेसिटी इत्यस्मिन् पर्याप्ततया दुष्प्रभावः आपतति। अतः अहं सर्वान् प्रति वक्तुमिच्छामि यत् एतेभ्यः वस्तुभ्यः आत्मानं रक्षयन्तु, आत्मनः स्वास्थ्यस्य ध्यानं साधयन्तु च इत्येवमेव वर्तते अभ्यर्थना भवद्भ्यः यत् सहोत्थानेन वयं स्वकीयं राष्ट्रमपि उत्थापयिष्यामः इति। धन्यवादाः। नीरजवर्य, भवते भूरिशः आभारभावाः। सुप्रसिद्धया क्रीडिकया निखत जरीन वर्ययापि विषयेऽस्मिन् स्वमतं स्थापितमस्ति। हाय, मेरा नाम निखत जरीन है और मैं हरिओम, मम नाम निखत जरीन इत्यस्ति। अहं वारद्वयं विश्व मुष्टामुष्टीति प्रतियोगितायाः विजेत्री अस्मि। यथा वयं जानीमः यत् अस्मत् प्रधानमन्त्री श्री नरेन्द्र मोदी वर्यः मन की बात प्रसारणे ओबेसिटी इति विषयम् अवलम्ब्य चर्चां कृतवान्। मम मतानुसारं विषयोऽयं राष्ट्रियः वर्तते। अस्माभिः आत्मनः स्वास्थ्यम् अभिलक्ष्य गम्भीरता पालनीया, यतो हि अस्मद्देशे स्थूलता यया द्रुतगत्या वरिवर्धमाना अस्ति सा अस्माभिः अवरोधनीया। अपि च चेष्टा एषैव कर्तव्या यदस्माभिः यथाशक्यम् एका स्वास्थ्यप्रदा जीवनचर्या परिपालनीया इति। अहं स्वयमपि एका क्रीडिका सत्यपि प्रयते यत् एकां स्वास्थ्यप्रदां भोजनचर्यां परिपालयेयमिति। मया त्रुटिवशादपि यदि तैलाधिक्ययुतम् अस्वास्थ्यकरं वा भोजनं गृहीतं तर्हि मम क्रीडायां प्रतिकूलप्रभावः परिलक्षितः। तथा च अहं रिङ्गाख्ये क्रीडाङ्गणे शीघ्रमेव क्लान्ता भवामि च। अतश्चाहं प्रयासं करोमि यत् यथाशक्यम् एडिबल ऑयल इत्येतादृशवस्तूनां न्यूनतयैव प्रयोगं कुर्यामिति। अपि च तस्य स्थाने स्वास्थ्यप्रदं भोजनम् अनुसरेम, प्रतिदिनं च शारीरिककार्याणि च कुर्याम इति। येन कारणेन अहं सर्वदेव हि सुस्था भवामि। सहैव हि विचारयामि यद् अस्मादृशाः सामान्यजनाः ये प्रतिदिनं कार्यक्षेत्रं गच्छन्ति, मन्ये सर्वेपि स्वास्थ्यदृशा गभीराः स्युः। अथ च वयं प्रतिदिनं शारीरिकक्रियाकलापान् करवाम, येन कारणेन वयं हृदयाघात कर्कटादि रोगेभ्यः दूरे भवेम, आत्मानं च सुस्थं स्थापयेम। यतो हि सुस्थाः वयं, सुस्थं भारतं च। निखतवर्यया निश्चयेन केचन बिन्दवः समुट्टङ्किताः सन्ति। आयान्तु इदानीं डॉक्टर देवीशेट्टी महोदयः किं वदति इति शृण्मः। यथा भवन्तः सर्वे जानन्ति यत् सः अत्यन्तः सम्मानितः वैद्यः अस्ति, यः अस्मिन् विषये निरन्तरं कार्यं कुर्वन् वर्तते। I would like to thank अहम् अस्माकं माननीय प्रधानमन्त्रिणे तस्य सर्वाधिक लोकप्रियतमे मन की बात कार्यक्रमे स्थूलत्वस्य विषये जागृतीकरणाय धन्यवादं दातुम् इच्छामि। अद्यत्वे स्थूलता सौन्दर्य प्रसाधन समस्या नैव अस्ति, एषा अतीव गभीरा चिकित्सा सम्बद्ध समस्या अस्ति। अद्यत्वे भारते अधिकांश युवकाः प्रायशः स्थूलाः सन्ति। अद्यत्वे स्थूलत्वस्य मुख्य कारणं न्यूनगुणयुतस्य आहारस्य ग्रहणमस्ति। विशेषतः कार्बोहाइड्रेट्स,
अर्थात् तण्डुलस्य चपाती इत्यस्य शर्कराया च आधिक्येन सम्प्राप्तिः तथा च अवश्यमेव तैलस्य अत्यधिक उपभोगोऽपि स्थूलता, हृदयरोगम्, उच्च रक्तचापं, मेद, यकृत इत्यादीः प्रमुखाः चिकित्सा सम्बद्ध समस्याः च जनयति। अतः सर्वान् यूनः प्रति मम परामर्शः अस्ति यत् व्यायामम् आरभन्ताम् आत्मनः आहारस्य नियन्त्रणं कुर्वन्तु, अतीव सक्रियाः भवन्तु, आत्मनः भारस्य निरीक्षणं नियमिततया कुर्वन्तु च। पुनः एकवारम् अहं भवतां सर्वेषां सुस्वास्थ्ययुतं भविष्यम् ईश्वरस्य आशीर्वादं च शुभं भाग्यं च भवेदिति प्रार्थये। मित्राणि, भोजने तैलस्य न्यूनप्रयोगः स्थूलत्वस्य निवारणं च न केवलं व्यक्तिगतः विकल्पः अपितु परिवारं प्रति अस्माकं दायित्वमपि अस्ति। भोजने तैलस्य अत्यधिकप्रयोगेण हृद्रोगः, मधुमेहः, उच्चरक्तचापः चेत्यादयः अनेके रोगाः भवितुम् अर्हन्ति। आहारे लघुपरिवर्तनं कृत्वा वयम् आत्मनः भविष्यं सुदृढं, स्वस्थं, रोगमुक्तं च कर्तुं शक्नुमः। अतएव अस्माभिः विलम्बं विनैव अस्यां दिशि सत्प्रयासाः वरिवर्धनीयाः, स्वकीये जीवने च अवतारणीयाः। वयं सर्वे सम्मिल्य विषयमिमं क्रीडात्वेनैव बहु प्रभाविरूपेण जीवने अवतारयितुं शक्नुमः। यथा अद्य मन की बात इत्यस्य अस्मात् संस्करणात् अनन्तरम् अहं 10 जनानां सम्मुखं समाह्वानत्वेन स्थापयिष्यामि यत् ते स्वकीये भोजने प्रतिशतं 10 यावत् तैलं न्यूनीकर्तुं शक्ष्यन्ति। सहैव हि ते अन्यान् 10 जनानपि एतादृशमेव समाह्वानं स्थापयन्तु इति वदिष्यामि। मम विश्वासो वर्तते यत् अनेन ओबेसिटी इत्यनेन सह संघर्षे साहाय्यं भविष्यति इति। सखायः एशियाटिक सिंहः, हंगुल, पिग्मी होक्स, सिंहपुच्छ, मक्क इत्येतेषु किं साम्यम् अस्ति इति भवन्तः जानन्ति वा? उत्तरम् अस्ति यत् एते विश्वस्मिन् अन्यत्र कुत्रापि न दृश्यन्ते, केवलम् अस्माकं देशे एव सन्ति। वस्तुतः आस्माकीनः वनस्पतिः जीवजन्तूनां च सन्तोलनम् आत्यन्तिकरूपेण जीवनपर्यावरणव्यवस्थायाः उदाहरणभूतमस्ति। एते वन्यजीवाः अस्माकम् इतिहासे, संस्कृतौ च अन्तर्निविष्टाः सन्ति। बहवः पशवः अस्माकं देवता देवानां वाहनरूपेण अपि दृश्यन्ते। मध्यभारते बाघेश्वरो बहुभिः जनजातिभिः पूज्यते। भगवान् अय्यप्पा इत्यस्य अपि व्याघ्रेण सह अतीव गभीरः सम्बन्धः अस्ति। सुन्दरवन प्रदेशे बोन्बीबी इत्यस्य पूजा भवति, यस्य चालकः व्याघ्रः अस्ति। अस्माकं समीपे कर्णाटकस्य हुलिवेशा, तमिलनाडुराज्यस्य पूली, केरलस्य पुलिकली इत्यादीनि बहूनि सांस्कृतिक नृत्यानि सन्ति यानि प्रकृत्या वन्यजीवैश्च सम्बद्धानि सन्ति। अहं मम आदिवासी भगिनी भ्रातॄन् प्रति अपि कृतज्ञतां प्रकटयितुम् इच्छामि, यतो हि ते वन्यजीव संरक्षण सम्बद्धेषु कार्येषु सक्रियरूपेण भागं वहन्ति। कर्णाटकस्य बीआरटी व्याघ्र संरक्षण क्षेत्रे व्याघ्राणां संख्या निरन्तरं वर्धमाना अस्ति, यतः व्याघ्रपूजकाः सोलिगा जनजातयः अस्मिन् प्रदेशे निवसन्ति, येन मानव पशु संघर्षः नगण्यमिव सञ्जातः अस्ति। गुजरात राज्येपि जनैः गीर इत्यत्र एशियाटिक लायन्स इत्येतेषां सुरक्षा संरक्षणयोः महत्वपूर्णं योगदानं प्रदत्तं। तैः संसाराय प्रदर्शितं यत् प्रकृत्या सह सहास्तित्वं किं भवति इति। सखायः एभिः सत्प्रयासैः एव गतेषु अनेकेषु वर्षेषु व्याघ्राः, चित्रकाः, एशियाटिक सिंहाः, एकचराः, कर्दममृगाश्च जनसंख्यादृष्ट्या च जवेन वरिवर्धमानाः वर्तन्ते। भारते वन्यप्राणिनां विविधता कियती सुन्दरा वर्तते, एतदपि ध्यातव्यमस्ति। यदि एशियाटिक सिंहाः देशस्य पश्चिमभागे दृश्यन्ते, व्याघ्रस्य प्रदेशः पूर्वमध्यदक्षिणभारते चास्ति। भारतस्य प्रत्येकं भागः न केवलं प्रकृत्या संवेदनशीलः अस्ति, अपितु वन्यजीव संरक्षणाय अपि प्रतिबद्धः वर्तते। अंडमान निकोबार द्वीपैः सह बहवीभिः वंशपरम्पराभिः सम्बद्धस्य अनुराधाराव इत्यस्य विषये मया कथितमस्ति यत् अनुराधावर्या अल्पवयसि एव पशुकल्याणाय समर्पिता आसीत्। दशकत्रयं यावत् सा मृगाणां, मयूराणां च रक्षणम् आत्मनः कार्यम् अस्ति इति मत्वा कृतवती। जनाः तां मृगमहिला इति कथयन्ति। अग्रिममासे आरम्भे एव वयं विश्व वन्यजीव दिवसम् आचरामः।
वन्यजीव संरक्षण संबद्धान् जनान् अवश्यमेव प्रोत्साहयन्तु इति अहं भवन्तं प्रार्थये। इदानीं क्षेत्रे अस्मिन् बहव्यः स्टार्टअप इत्याख्या नवोद्योग संस्थाः अपि उद्भूताः सन्ति इति मत्कृते अतीव सन्तोषस्य विषयः अस्ति। सखायः एषः बोर्ड इति परीक्षाणां कालोऽस्ति। अहं मम युवमित्रेभ्यः परीक्षायोद्धृभ्यः परीक्षार्थं शुभाशयान् ददामि। भवान् कामपि चिन्तां विना पूर्णतया सकारात्मकरूपेण स्वीयोत्तरपत्राणि लिखन्तु। प्रतिवर्षं परीक्षा पे चर्चा इत्यस्मिन् वयं परीक्षा सम्बद्धेषु विभिन्नेषु विषयेषु परीक्षायोद्धृभिः सह वार्तालापं कुर्मः। अहं प्रसन्नोऽस्मि यत् अधुना कार्यक्रमोऽयं संस्थागतरूपं स्वीकरोति, तथा च नूतनाः विशेषज्ञाः अपि तत्र संलग्नाः भवन्ति। वर्षेऽस्मिन् वयं परीक्षा पे चर्चा इतीदं नूतनरूपेण कर्तुं प्रयतितवन्तः। विशेषज्ञैः सह 8 भिन्नानि प्रकरणानि अपि समाविष्टानि आसन्। वयं समग्र परीक्षाभ्यः आरभ्य स्वास्थ्य परिचर्यां, मानसिक स्वास्थ्यं तथा च आहारम् इत्यादीन् विषयान् स्वीकरिष्यामः। तस्मिन्नेव समये पूर्वशीर्षस्थाने स्थिताः प्रतिभागिनः अपि सर्वेभ्यः स्वीयविचारान् अनुभवान् च प्रकटितवन्तः। बहवः युवकाः तेषां पितरौ शिक्षकाः च मह्यं विषयेऽस्मिन् पत्राणि लिखितवन्तः। ते उक्तवन्तः यत् तेभ्यः अस्य कार्यक्रमस्य स्वरूपं रोचते, यतः प्रत्येकं विषयः विस्तरेण चर्चितः। इंस्टाग्राम इत्यत्र अस्माकं युवमित्राणि अपि एतानि प्रकरणानि बहुसंख्यया दृष्टवन्तः। दिल्ली नगरस्य सुन्दर नर्सरी मध्ये आयोजितमिमं कार्यक्रमं दृष्ट्वा भवन्तः अपि प्रसन्नाः अभवन्। अस्माकं युवमित्राणि ये अद्यापि परीक्षा पे चर्चा इत्यस्य एतानि प्रकरणानि द्रष्टुं न शक्तवन्तः, ते नमो ऐप् इत्यत्र एतानि प्रकरणानि अवश्यं पश्यन्तु। पुनः एकवारं मम परीक्षायोद्धृभ्यः सन्देशः अस्ति, प्रसन्नः चिन्तामुक्तश्च भव इति। मम प्रियाः देशवासिनः, समयेऽस्मिन् मम मनोगतमिति चर्चायाम् एतावदेव। अग्रिमे मासे पुनः नूतनविषयैः सह वयं मिलित्वा मन की बात प्रसारणं करिष्यामः। भवन्तः मह्यं स्वीयपत्राणि स्वीयसन्देशान् च प्रेषयन्तु। स्वस्थाः भवेयुः, प्रसन्नाश्च भवेयुः भवन्तः। बहुशः धन्यवादाः। नमस्कारः।